शिवाय दीपं ज्योति परब्रह्म दीपं ज्योति जनार्दन दीपं तुमहरि पापपूजा दीपं नमस्ते महाप्रभो विश्वेश्वराय महादेवाय नमो नमस्ते। कर्पूरघोरं करुणापदार संसारसारं भुजेन्द्रहारं सदा वसन्तं हृदयारविन्दभवमानि नमामि। ॐ नमः हर हर महादेव शिव शम्भो पार्वतीपतये नमो नमस्ते। दीपं समर्पयामि, नमस्करोमि। हरिः ॐ भूर्भुवः स्वः। ॐ नमस्ते रुद्रमन्यवैकवे नमः वाव्यपतिते नमः जाते रुद्रसुभाकरपापकाशिनी दयानुसन्तमयकृच्छन्दाविजाकचिः। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनं कृपारुकवन्दनामुत्रमुखे वामतात अहिमाप्रभव विश्वेश्वराय महादेवाय नमो नमस्ते। संसारसुखिरः अजिशुभः अङ्ग्रकाय नमः। मार्गशिरमासे शुभशुक्लपक्षे अद्यः पञ्चमतिथौ तस्य उत्तराषाढनक्षत्रे मकरराशिभास्करेः विचारस्य चन्द्रमसीः तथा तरावरानक्षत्रजमानिश समस्तङ्करभक्तमानकरमनस्कामनापुण्यकर बोलान्तकबार हरि बोल। ॐ नमः शिवाय हर हर महादेव। यः तत्पुरुषाय विधिमय महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ नमः शिवाय। ॐ हे दयामय उपामय करुणामय संसारमय।